प्रदोषपूजास्तोत्रं ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाममनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवस्तावदुमासहायचरणाम्भोजं प्रदोषे मुहुर्विल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजाविरताः कदापि न भवन्तेवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् न जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयो निगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तराव्यापृतः आराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंसः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयैः प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माताव्यभिचारिणी सुनकजा जातापि सारासभैः ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवाद्यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादरब् व्यवहारैर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनैः। बिल्वैरप्यमलैरमन्दविलसद्गन्धैरमरन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गैर्दिनयापनं भवतु मे यः सायमीशार्चनं। ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना। नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतीक्षणमपि श्रीमन्विरूपाक्षमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युगरेश्वरप्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते। तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते। संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवैः लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना। ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहाधारः सुराराधितः। पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम्। किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो। न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम्। सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तद्वन्नान्यविशेषकारनियमाचारैः सा तुष्यत्यपि। तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे। येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेऽनुभुजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मज स्थालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्तु सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। शरणां यातु शङ्करम्। श्रीस्कान्दोक्तं प्रदोषस्तोत्राष्टकं। जय जय श्री शाम्ब सदाशिवार्पणमस्तु। श्रीशिवरक्षास्तोत्रं। श्रीगणेशाय नमः। अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवो देवता अनुष्टुप् छन्दः। श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु। जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटे व्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः ऊरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापुनीयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्री शिवरक्षा स्तोत्रं जय जय श्री सदाशिवार्पणमस्तु। प्रदोषपूजा स्तोत्रम्। ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा। देवस्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर्विल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः। तत्पूजाविरताः कदापि न भवन्तेवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् न जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तराव्यापृतः। आराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंसः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयैः प्रदोषसमये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सा रासभैः। ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः। तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवाद्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा। यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादरब् व्यवहारैर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनैः। बिल्वैरप्यमलैरमन्दविलसद्गन्धैरमरन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गैर्दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वा नन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शङ्करनामरूपसुसुधा पुरादरा स्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः। रुद्राक्षाभरणः प्रतीक्षणमपि श्रीमन्विरूपाक्षमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युगरेश्वरप्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते। तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते। संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवैः लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना। ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहाधारः सुराराधितः। पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम्। किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो। न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम्। सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तद्वन्नान्यविशेषकारनियमाचारैः सा तुष्यत्यपि। तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेऽनुभुजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मज स्थालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्तु सुराधिनाथा। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। शरणां यातु शङ्करम्। श्रीस्कान्दोक्तं। प्रदोषस्तोत्राष्टकं जय जय श्री शाम्ब सदाशिवार्पणमस्तु। श्री शिवरक्षास्तोत्रं श्रीगणेशाय नमः। अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवो देवता अनुष्टुप् छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः ऊरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापुनीयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्री शिवरक्षास्तोत्रं जय जय श्री सदाशिवार्पणमस्तु। प्रदोषपूजास्तोत्रं ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा। देवस्तावदुमासहायचरणाम्भोजं प्रदोषे मुहुर्विल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः। तत्पूजाविरताः कदापि न भवन्त्येवामृता स्वादने। को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः। सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च। त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् न जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम्। पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तराव्यापृतः। आराधनसाधनादिविमुखो भूभाररूपः परम्। तद्वंसः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना। ब्रह्माण्डप्रलयैः प्रदोषसमये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः। तन्माताव्यभिचारिणी सुनकजा जातापि सारासभैः। ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः। तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः। तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा। सन्तोषैर्धनधान्यदारविभवाद्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा। यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः। नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादरब्। व्यवहारैर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमा कान्तं प्रदोषेषु यः। क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनैः। बिल्वैरप्यमलैरमन्दविलसद्गन्धैरमरन्दान्वितैः। कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गैर्दिनयापनं भवतु मे यः सायमीशार्चनम्। ध्यात्वा नन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शङ्करनामरूपसुसुधा पुरादरा स्वादन। व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमी सार्चना। नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतीक्षणमपि श्रीमन्विरूपाक्षमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युगरेश्वरप्रभृतयः श्रीहाटके सार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते। तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते। संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवैः लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना। ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहाधारः सुराराधितः। पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम्। किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो। न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम्। सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तद्वन्नान्यविशेषकारनियमाचारैः सा तुष्यत्यपि। तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेऽनुभुजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मज स्थालोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्तु सुराधिनाथा। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। शरणां यातु शङ्करम्। श्रीस्कान्दोक्तं प्रदोषस्तोत्राष्टकं। जय जय श्री शाम्ब सदाशिवार्पणमस्तु। श्री शिवरक्षास्तोत्रं। श्रीगणेशाय नमः। अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवो देवता अनुष्टुप् छन्दः। श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषण। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। ऊरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापुनीयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्री शिवरक्षा स्तोत्रं जय जय श्री सदाशिवार्पणमस्तु। प्रदोषपूजा स्तोत्रम्। ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा। देवस्तावदुमासहायचरणाम्भोजं प्रदोषे मुहुर्विल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः। तत्पूजाविरताः कदापि न भवन्ते वामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् न जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयो निगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तराव्यापृतः। आराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंसः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयैः प्रदोषसमये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारासभैः। ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः। तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा। सन्तोषैर्धनधान्यदारविभवाद्यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा। यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादरब् व्यवहारैर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनैः बिल्वैरप्यमलैरमन्दविलसद्गन्धैरमरन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गैर्दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वा नन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शङ्करनामरूपसुसुधा पुरादरा स्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतीक्षणमपि श्रीमन्विरूपाक्षमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युगरेश्वरप्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते। तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते। संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवैः लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना। ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सा यस्यास्ति स एव भाग्यनिवहाधारः सुराराधितः। पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम्। किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो। न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम्। सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तद्वन्नान्यविशेषकारनियमाचारैः सा तुष्यत्यपि। तस्मात् सायमुमा सहायभजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्रा। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेऽनुभुजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मज स्थालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्तु सुराधिनाथा। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। शरणां यातु शङ्करम्। श्रीस्कान्दोक्तं प्रदोषस्तोत्राष्टकं। जय जय श्री शाम्ब सदाशिवार्पणमस्तु। श्री शिवरक्षा स्तोत्रम्। श्री गणेशाय नमः। अस्य श्री शिवरक्षा स्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिवप्रीत्यर्थं शिवरक्षा स्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषण। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। ऊरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापुनीयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्री शिवरक्षा स्तोत्रं। जय जय श्री सदाशिवार्पणमस्तु।